श्री भानुविनायकस्तोत्रम्। नमस्ते गणनाथाय तेजसाम्पदये नमः। अनामयाय देवेश आत्मनेदे नमो नमः। ब्रह्मणां पदये तुभ्यं जीवानां पदये नमः। आगुवाहनगायैव शब्दास्वाय नमो नमः। स्वानन्दवासिने तुभ्यं शौरलोकनिवासिने चतुर्भुजधरायैव सहस्रकिरणाय च सिद्धिबुद्धिपदे तुभ्यं संज्ञानादाय ते नमः। विघ्नहन्त्रे तमोहन्त्रे हेरम्बाय नमो नमः। अनन्तविभवायैव नामरूपप्रधारिणे मायाजालकसर्वेश सर्वपूज्याय ते नमः। ग्रहराजाय दीप्तीनां दीप्तिदाय यशस्विने गणेशाय परेशाय विघ्नेशाय नमो नमः। विवस्वते भानवेदे रवये ज्योतिषां पदे लम्बोदरैकदन्ताय महोद्गडाय ते नमः। यः सूर्यो विगतशोभि न भेदो दृश्यते कदा भक्तिं देहि गजास्य त्वं द्वितीयां मे नमो नमः। किं स्तौमि त्वां गणाधीश योगागारस्वरूपिणं चतुर्था भज्य स्वात्मानं केलसि त्वं न संशयः। एवं स्वस्य स्तुतिं श्रुत्वा विकटो रूपमादते वामाङ्गे संज्ञया युक्तं गजवक्त्रादिचिह्नितं तं दृष्ट्वा प्रणनामादा नूरुर्हर्षसमन्वितः तं जगादगणाधीशो वरं वृणुहृदीप्सितं त्वया कृतमिदं स्तोत्रं सर्वसिद्धिप्रदायकं भविष्यति न सन्देहश्चिन्तितं च लभेत्परम् शृणुयाद्वा जपेत्वापि तस्य किञ्चिन्न दुर्लभं भविष्यति महाभक्षिन् मम सन्तोषकारकम् इति श्रीमन्मुद्गले महापुराणे षष्ठे खण्डे अरुणकृतश्रीभानुविनायकस्तोत्रं सम्पूर्णम्।